गङ्गातरङ्गरमणीयजटाकलापम् गौरीनिरन्तरविभूषितवामभागम् नारायणप्रियमनङ्गमदापहारम् वा राणसी पुरपतिं भज विश्वनाथम् वाचा वागीशविष्णुसुरसेवितपादपीठं वामेन विग्रहवरेण कलत्रवन्तं वाणसी पुरपतिं भज विश्वनाथं भूताधिपं भुजगभूषणभूषिताङ्गं व्याघ्राजिनां भरधरं जटिलं त्रिनेत्रम् पाशाङ्कुशाभयवरप्रदशूलपाणिं वारा वाराणसी पुरपतिं भज विश्वनाथं शीतांशु शोभितकिरीटविराजमानं फाले क्षणानलविशोषित पञ्चभाण वाराणसी पुरपतिं भज विश्वनाथं पञ्चाननं दुरितमत्तमतङ्गजानां नागान्तकं दनुजपुङ्गवपन्नगानां दावानलं मरणशोकजराटवीणा वाराणसी पुरपतिं भज तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयं नादात्मकं सकलनिष्कलमात्मरूपं वाराणसीपुरपतिं पुरपतिं भज विश्वनाथम् आशां विहाय परिहृत्य परस्य निन्दाम् पापेरतिं च सुनिवार्यमनं समाधौ हादाय परेशम् वाराणसी पुरपतिं भज विश्वनाथम् रागादिदोषरहितं स्वजनानुरागं वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यधैर्यसुभगं गरलाभिरामं वाराणसी पुरपतिं भज विश्वनाथम् हस्तवनं शिवस्य वाक्यातमष्टकविदं पठते मनुष्यः विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिम् सम्प्राह्य देहविलहे लभते च मोक्षम् विश्वनाथाष्टकमिदं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते इति श्रीव्यासप्रणीतं श्रीविश्वनाथाष्टकं सम्पूर्णं श्रीकृष्णार्पणमस्तु